हरिः ॐ अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन सषष्ठशवकाः सुभदरिकाङ्गाम्बि लवासिनीम् खड्गं चक्रगदेषु चापपरिघान् शूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तवोत्स्वपिते हरो कमलजो हन्तुं मधुं कैटभम् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजार्थे विलेपनार्थे दिव्यचन्दनं समर्पयामि। श्रीखण्डं चन्दनं दिव्यं गण्डाढ्यं सुमनोहरं विलेपरं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम्। चन्दनं समर्पयामि। चन्दनस्योपरि अक्षतान् समर्पयामि। अहिरिव भोगैः पर्येति बाहुञ्जाय हेतिं परिबाधमानः हस्तगणोऽभिषभाभ्यजोनान् विद्वान् भूमा पूमाग्गुसं परिपातुभ्यशवतः हरिद्रादिकुङ्कुमं सकलसौभाग्यद्रव्यं समर्पयामि। ऋतुकालोद्भवपुष्पं समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया ऋतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। ऋतुकालोद्भवपुष्पं समर्पयामि। सायङ्काले उपहारनैवेद्यं निवेदयामि।